श्री गणेशाय नमः। श्री पितृ अष्टोत्तर शतनामावली। प्रिय भक्तों, पितृदेवों की अपार कृपा प्राप्ति के लिए तथा घर में सुख शांति और समृद्धि की प्राप्ति के लिए और पितृदोष निवारण के लिए साथ साथ में हर मनोकामना को पूर्ण करने के लिए हमें नित्य ही पितृदेवताओं के इन पावन 108 नामों को श्रवण अवश्य करना चाहिए। आइए श्रवण करते हैं। ॐ पितृभ्यां नमः। ॐ सोमाय नमः। ॐ अग्निस्वात्तेभ्यः नमः। ॐ वार्हिस्देभ्यः नमः। ॐ अर्चिस्मतेभ्यः नमः। ॐ हविर्भुजेभ्यः नमः। ॐ अग्निस्वात्तपितृदेवाय नमः। ॐ वसुभ्यः नमः। ॐ रुद्राय नमः। ॐ आदित्याय नमः। ॐ ब्रह्मर्षिभ्यः नमः। ॐ देवर्षिभ्यः नमः। ॐ श्राद्धप्रियाय नमः। ॐ स्वधाकारिणे नमः। ॐ दत्तात्रेयाय नमः। ॐ यमाय नमः। ॐ धर्मराजाय नमः। ॐ वरुणाय नमः। ॐ कुशस्थली निवासिने नमः। ॐ अनंताय नमः। ॐ विश्वरूपाय नमः। ॐ सुप्रीताय नमः। ॐ भक्तवत्सलाय नमः। ॐ धर्माय नमः। ॐ श्रद्धायै नमः। ॐ स्वधायै नमः। ॐ प्रेतनाशाय नमः। ॐ भूतशान्तिकराय नमः। ॐ कुलवत्सलाय नमः। ॐ दयालवे नमः। ॐ अनुकम्पाय नमः। ॐ महायशसे नमः। ॐ महाशक्तये नमः। ॐ अनन्तवीर्याय नमः। ॐ महादेवाय नमः। ॐ भूतभावनाय नमः। ॐ पितृमोक्षप्रदाय नमः। ॐ दोषनाशाय नमः। ॐ भयहराय नमः। ॐ भक्तरक्षकाय नमः। ॐ श्राद्धप्रियाय नमः। ॐ फलप्रदाय नमः। ॐ नमस्तेभ्यः नमः। ॐ सर्वेशाय नमः। ॐ नित्यशान्तिदाय नमः। ॐ पुरातनाय नमः। ॐ कल्पान्ताय नमः। ॐ सच्चिदानन्दमूर्तये नमः। ॐ अव्यक्ताय नमः। ॐ त्रिपुरान्तकाय नमः। ॐ स्तवप्रियाय नमः। ॐ श्राद्धकर्ता प्रेमप्रियाय नमः। ॐ आप्तवाच्याय नमः। ॐ सत्यानन्दाय नमः। ॐ सद्गतिप्रदाय नमः। ॐ महापुरुषाय नमः। ॐ ज्ञानीनां वन्द्याय नमः। ॐ विश्वात्मने नमः। ॐ सर्वगम्याय नमः। ॐ कल्याणाय नमः। ॐ मृत्युञ्जयाय नमः। ॐ सोमप्रियाय नमः। ॐ स्वर्गद्वारप्रदर्शकाय नमः। ॐ भूतभावनाय नमः। ॐ चतुर्वेदिभ्यः नमः। ॐ अनुकम्पिताय नमः। ॐ महाधर्माय नमः। ॐ सच्चित्सुखाय नमः। ॐ लीलामयाय नमः। ॐ आत्मस्वरूपाय नमः। ॐ स्नेहवत्सलाय नमः। ॐ ब्रह्मनिष्ठाय नमः। ॐ श्रद्धालुभ्यः नमः। ॐ पितामहाय नमः। ॐ स्वस्तिकाय नमः। ॐ सोमवांसम्भूताय नमः। ॐ योगेशाय नमः। ॐ श्रुतिसङ्ग्रहाय नमः। ॐ ऋषिगणाय नमः। ॐ देवगणाय नमः। ॐ अपस्मारनाशनाय नमः। ॐ ज्ञानप्रदाय नमः। ॐ सौम्याय नमः। ॐ त्रैलोक्यगुरुवे नमः। ॐ अग्निहोत्रप्रियाय नमः। ॐ आहुतिस्वीकारकाय नमः। ॐ यज्ञसिद्धिकराय नमः। ॐ धर्मसंस्थापकाय नमः। ॐ उपासकप्रियाय नमः। ॐ ब्रह्मवर्चससे नमः। ॐ अपत्यरक्षकाय नमः। ॐ गृहशान्तिप्रदाय नमः। ॐ स्वर्गदाता नमः। ॐ पुण्यदायकाय नमः। ॐ अपमृत्युहराय नमः। ॐ रोगनाशकाय नमः। ॐ सन्ततिकराय नमः। ॐ धनदायकाय नमः। ॐ आत्मबन्धवाय नमः। ॐ आचार्याय नमः। ॐ पुण्यवृद्धिकराय नमः। ॐ सत्सङ्गप्रियाय नमः। ॐ अमृतात्मने नमः। ॐ ब्रह्मरूपाय नमः। ॐ देवानां नमस्कृताय नमः। ॐ ब्रह्मलोकाय नमः। ॐ मोहविनाशकाय नमः। ॐ आत्मतृप्ताय नमः। ॐ पितृभ्यां नमः। ॐ सोमाय नमः। ॐ अग्निस्वात्तेभ्यः नमः। ॐ वार्हिस्देभ्यः नमः। ॐ अर्चिस्मतेभ्यः नमः। ॐ हविर्भुजेभ्यः नमः। ॐ अग्निस्वात्तपितृदेवाय नमः। ॐ वसुभ्यः नमः। ॐ रुद्राय नमः। ॐ आदित्याय नमः। ॐ ब्रह्मर्षिभ्यः नमः। ॐ देवर्षिभ्यः नमः। ॐ श्राद्धप्रियाय नमः। ॐ स्वधाकारिणे नमः। ॐ दत्तात्रेयाय नमः। ॐ यमाय नमः। ॐ धर्मराजाय नमः। ॐ वरुणाय नमः। ॐ कुशस्थली निवासिने नमः। ॐ अनन्ताय नमः। ॐ विश्वरूपाय नमः। ॐ सुप्रीताय नमः। ॐ भक्तवत्सलाय नमः। ॐ धर्माय नमः। ॐ श्रद्धायै नमः। ॐ स्वधायै नमः। ॐ प्रेतनाशाय नमः। ॐ भूतशान्तिकराय नमः। ॐ कुलवत्सलाय नमः। ॐ दयालवे नमः। ॐ अनुकम्पाय नमः। ॐ महायशसे नमः। ॐ महाशक्तये नमः। ॐ अनन्तवीर्याय नमः। ॐ महादेवाय नमः। ॐ भूतभावनाय नमः। ॐ पितृमोक्षप्रदाय नमः। ॐ दोषनाशाय नमः। ॐ भयहराय नमः। ॐ भक्तरक्षकाय नमः। ॐ श्राद्धप्रियाय नमः। ॐ फलप्रदाय नमः। ॐ नमस्तेभ्यः नमः। ॐ सर्वेशाय नमः। ॐ नित्यशान्तिदाय नमः। ॐ पुरातनाय नमः। ॐ कल्पान्ताय नमः। ॐ सच्चिदानन्दमूर्तये नमः। ॐ अव्यक्ताय नमः। ॐ त्रिपुरान्तकाय नमः। ॐ स्तवप्रियाय नमः। ॐ श्राद्धकर्ता प्रेमप्रियाय नमः। ॐ आप्तवाच्याय नमः। ॐ सत्यानन्दाय नमः। ॐ सद्गतिप्रदाय नमः। ॐ महापुरुषाय नमः। ॐ ज्ञानीनां वन्द्याय नमः। ॐ विश्वात्मने नमः। ॐ सर्वगम्याय नमः। ॐ कल्याणाय नमः। ॐ मृत्युञ्जयाय नमः। ॐ सोमप्रियाय नमः। ॐ स्वर्गद्वारप्रदर्शकाय नमः। ॐ भूतभावनाय नमः। ॐ चतुर्वेदिभ्यः नमः। ॐ अनुकम्पिताय नमः। ॐ महाधर्माय नमः। ॐ सच्चित्सुखाय नमः। ॐ लीलामयाय नमः। ॐ आत्मस्वरूपाय नमः। ॐ स्नेहवत्सलाय नमः। ॐ ब्रह्मनिष्ठाय नमः। ॐ श्रद्धालुभ्यः नमः। ॐ पितामहाय नमः। ॐ स्वस्तिकाय नमः। ॐ सोमवांसम्भूताय नमः। ॐ योगेशाय नमः। ॐ श्रुतिसङ्ग्रहाय नमः। ॐ ऋषिगणाय नमः। ॐ देवगणाय नमः। ॐ अपस्मारनाशनाय नमः। ॐ ज्ञानप्रदाय नमः। ॐ सौम्याय नमः। ॐ त्रैलोक्यगुरुवे नमः। ॐ अग्निहोत्रप्रियाय नमः। ॐ आहुतिस्वीकारकाय नमः। ॐ यज्ञसिद्धिकराय नमः। ॐ धर्मसंस्थापकाय नमः। ॐ उपासकप्रियाय नमः। ॐ ब्रह्मवर्चसे नमः। ॐ अपत्यरक्षकाय नमः। ॐ गृहशान्तिप्रदाय नमः। ॐ स्वर्गदाता नमः। ॐ पुण्यदायकाय नमः। ॐ अपमृत्युहराय नमः। ॐ रोगनाशकाय नमः। ॐ सन्ततिकराय नमः। ॐ धनदायकाय नमः। ॐ आत्मबन्धवाय नमः। ॐ आचार्याय नमः। ॐ पुण्यवृद्धिकराय नमः। ॐ सत्सङ्गप्रियाय नमः। ॐ अमृतात्मने नमः। ॐ ब्रह्मरूपाय नमः। ॐ देवानां नमस्कृताय नमः। ॐ ब्रह्मलोकाय नमः। ॐ मोहविनाशकाय नमः। ॐ आत्मतृप्ताय नमः। ॐ पितृभ्यां नमः। ॐ सोमाय नमः। ॐ अग्निस्वात्तेभ्यः नमः। ॐ वार्हिस्देभ्यः नमः। ॐ अर्चिस्मतेभ्यः नमः। ॐ हविर्भुजेभ्यः नमः। ॐ अग्निस्वात्तपितृदेवाय नमः। ॐ वसुभ्यः नमः। ॐ रुद्राय नमः। ॐ आदित्याय नमः। ॐ ब्रह्मर्षिभ्यः नमः। ॐ देवर्षिभ्यः नमः। ॐ श्राद्धप्रियाय नमः। ॐ स्वधाकारिणे नमः। ॐ दत्तात्रेयाय नमः। ॐ यमाय नमः। ॐ धर्मराजाय नमः। ॐ वरुणाय नमः। ॐ कुशस्थली निवासिने नमः। ॐ अनन्ताय नमः। ॐ विश्वरूपाय नमः। ॐ सुप्रीताय नमः। ॐ भक्तवत्सलाय नमः। ॐ धर्माय नमः। ॐ श्रद्धायै नमः। ॐ स्वधायै नमः। ॐ प्रेतनाशाय नमः। ॐ भूतशान्तिकराय नमः। ॐ कुलवत्सलाय नमः। ॐ दयालवे नमः। ॐ अनुकम्पाय नमः। ॐ महायशसे नमः। ॐ महाशक्तये नमः। ॐ अनन्तवीर्याय नमः। ॐ महादेवाय नमः। ॐ भूतभावनाय नमः। ॐ पितृमोक्षप्रदाय नमः। ॐ दोषनाशाय नमः। ॐ भयहराय नमः। ॐ भक्तरक्षकाय नमः। ॐ श्राद्धप्रियाय नमः। ॐ फलप्रदाय नमः। ॐ नमस्तेभ्यः नमः। ॐ सर्वेशाय नमः। ॐ नित्यशान्तिदाय नमः। ॐ पुरातनाय नमः। ॐ कल्पान्ताय नमः। ॐ सच्चिदानन्दमूर्तये नमः। ॐ अव्यक्ताय नमः। ॐ त्रिपुरान्तकाय नमः। ॐ स्तवप्रियाय नमः। ॐ श्राद्धकर्ता प्रेमप्रियाय नमः। ॐ आप्तवाच्याय नमः। ॐ सत्यानन्दाय नमः। ॐ सद्गतिप्रदाय नमः। ॐ महापुरुषाय नमः। ॐ ज्ञानीनां वन्द्याय नमः। ॐ विश्वात्मने नमः। ॐ सर्वगम्याय नमः। ॐ कल्याणाय नमः। ॐ मृत्युञ्जयाय नमः। ॐ सोमप्रियाय नमः। ॐ स्वर्गद्वारप्रदर्शकाय नमः। ॐ भूतभावनाय नमः। ॐ चतुर्वेदिभ्यः नमः। ॐ अनुकम्पिताय नमः। ॐ महाधर्माय नमः। ॐ सच्चित्सुखाय नमः। ॐ लीलामयाय नमः। ॐ आत्मस्वरूपाय नमः। ॐ स्नेहवत्सलाय नमः। ॐ ब्रह्मनिष्ठाय नमः। ॐ श्रद्धालुभ्यः नमः। ॐ पितामहाय नमः। ॐ स्वस्तिकाय नमः। ॐ सोमवांशम्भूताय नमः। ॐ योगेशाय नमः। ॐ श्रुतिसङ्ग्रहाय नमः। ॐ ऋषिगणाय नमः। ॐ देवगणाय नमः। ॐ अपस्मारनाशनाय नमः। ॐ ज्ञानप्रदाय नमः। ॐ सौम्याय नमः। ॐ त्रैलोक्यगुरुवे नमः। ॐ अग्निहोत्रप्रियाय नमः। ॐ आहुतिस्वीकारकाय नमः। ॐ यज्ञसिद्धिकराय नमः। ॐ धर्मसंस्थापकाय नमः। ॐ उपासकप्रियाय नमः। ॐ ब्रह्मवर्चसे नमः। ॐ अपत्यरक्षकाय नमः। ॐ गृहशान्तिप्रदाय नमः। ॐ स्वर्गदाता नमः। ॐ पुण्यदायकाय नमः। ॐ अपमृत्युहराय नमः। ॐ रोगनाशकाय नमः। ॐ सन्ततिकराय नमः। ॐ धनदायकाय नमः। ॐ आत्मबन्धवाय नमः। ॐ आचार्याय नमः। ॐ पुण्यवृद्धिकराय नमः। ॐ सत्सङ्गप्रियाय नमः। ॐ अमृतात्मने नमः। ॐ ब्रह्मरूपाय नमः। ॐ देवानां नमस्कृताय नमः। ॐ ब्रह्मलोकाय नमः। ॐ मोहविनाशकाय नमः। ॐ आत्मतृप्ताय नमः। ॐ पितृभ्यां नमः। ॐ सोमाय नमः। ॐ अग्निस्वात्तेभ्यः नमः। ॐ वार्हिस्देभ्यः नमः। ॐ अर्चिस्मतेभ्यः नमः। ॐ हविर्भुजेभ्यः नमः। ॐ अग्निस्वात्तपितृदेवाय नमः। ॐ वसुभ्यः नमः। ॐ रुद्राय नमः। ॐ आदित्याय नमः। ॐ ब्रह्मर्षिभ्यः नमः। ॐ देवर्षिभ्यः नमः। ॐ श्राद्धप्रियाय नमः। ॐ स्वधाकारिणे नमः। ॐ दत्तात्रेयाय नमः। ॐ यमाय नमः। ॐ धर्मराजाय नमः। ॐ वरुणाय नमः। ॐ कुशस्थली निवासिने नमः। ॐ अनन्ताय नमः। ॐ विश्वरूपाय नमः। ॐ सुप्रीताय नमः। ॐ भक्तवत्सलाय नमः। ॐ धर्माय नमः। ॐ श्रद्धायै नमः। ॐ स्वधायै नमः। ॐ प्रेतनाशाय नमः। ॐ भूतशान्तिकराय नमः। ॐ कुलवत्सलाय नमः। ॐ दयालवे नमः। ॐ अनुकम्पाय नमः। ॐ महायशसे नमः। ॐ महाशक्तये नमः। ॐ अनन्तवीर्याय नमः। ॐ महादेवाय नमः। ॐ भूतभावनाय नमः। ॐ पितृमोक्षप्रदाय नमः। ॐ दोषनाशाय नमः। ॐ भयहराय नमः। ॐ भक्तरक्षकाय नमः। ॐ श्राद्धप्रियाय नमः। ॐ फलप्रदाय नमः। ॐ नमस्तेभ्यः नमः। ॐ सर्वेशाय नमः। ॐ नित्यशान्तिदाय नमः। ॐ पुरातनाय नमः। ॐ कल्पान्ताय नमः। ॐ सच्चिदानन्दमूर्तये नमः। ॐ अव्यक्ताय नमः। ॐ त्रिपुरान्तकाय नमः। ॐ स्तवप्रियाय नमः। ॐ श्राद्धकर्ता प्रेमप्रियाय नमः। ॐ आप्तवाच्याय नमः। ॐ सत्यानन्दाय नमः। ॐ सद्गतिप्रदाय नमः। ॐ महापुरुषाय नमः। ॐ ज्ञानीनां वन्द्याय नमः। ॐ विश्वात्मने नमः। ॐ सर्वगम्याय नमः। ॐ कल्याणाय नमः। ॐ मृत्युञ्जयाय नमः। ॐ सोमप्रियाय नमः। ॐ स्वर्गद्वारप्रदर्शकाय नमः। ॐ भूतभावनाय नमः। ॐ चतुर्वेदिभ्यः नमः। ॐ अनुकम्पिताय नमः। ॐ महाधर्माय नमः। ॐ सच्चित्सुखाय नमः। ॐ लीलामयाय नमः। ॐ आत्मस्वरूपाय नमः। ॐ स्नेहवत्सलाय नमः। ॐ ब्रह्मनिष्ठाय नमः। ॐ श्रद्धालुभ्याय नमः। ॐ पितामहाय नमः। ॐ स्वस्तिकाय नमः। ॐ सोमवंशसम्भूताय नमः। ॐ योगेशाय नमः। ॐ श्रुतिसङ्ग्रहाय नमः। ॐ ऋषिगणाय नमः। ॐ देवगणाय नमः। ॐ अपस्मारनाशनाय नमः। ॐ ज्ञानप्रदाय नमः। ॐ सौम्याय नमः। ॐ त्रैलोक्यगुरुवे नमः। ॐ अग्निहोत्रप्रियाय नमः। ॐ आहुतिस्वीकारकाय नमः। ॐ यज्ञसिद्धिकराय नमः। ॐ धर्मसंस्थापकाय नमः। ॐ उपासकप्रियाय नमः। ॐ ब्रह्मवर्चसे नमः। ॐ अपत्यरक्षकाय नमः। ॐ गृहशान्तिप्रदाय नमः। ॐ स्वर्गदाता नमः। ॐ पुण्यदायकाय नमः। ॐ अपमृत्युहराय नमः। ॐ रोगनाशकाय नमः। ॐ सन्ततिकराय नमः। ॐ धनदायकाय नमः। ॐ आत्मबन्धवाय नमः। ॐ आचार्याय नमः। ॐ पुण्यवृद्धिकराय नमः। ॐ सत्सङ्गप्रियाय नमः। ॐ अमृतात्मने नमः। ॐ ब्रह्मरूपाय नमः। ॐ देवानां नमस्कृताय नमः। ॐ ब्रह्मलोकाय नमः। ॐ मोहविनाशकाय नमः। ॐ आत्मतृप्ताय नमः। ॐ पितृभ्यां नमः। ॐ सोमाय नमः। ॐ अग्निस्वात्तेभ्यः नमः। ॐ वार्हिस्देभ्यः नमः। ॐ अर्चिस्मतेभ्यः नमः। ॐ हविर्भुजेभ्यः नमः। ॐ अग्निस्वात्तपितृदेवाय नमः। ॐ वसुभ्यः नमः। ॐ रुद्राय नमः। ॐ आदित्याय नमः। ॐ ब्रह्मर्षिभ्यः नमः। ॐ देवर्षिभ्यः नमः। ॐ श्राद्धप्रियाय नमः। ॐ स्वधाकारिणे नमः। ॐ दत्तात्रेयाय नमः। ॐ यमाय नमः। ॐ धर्मराजाय नमः। ॐ वरुणाय नमः। ॐ कुशस्थली निवासिने नमः। ॐ अनन्ताय नमः। ॐ विश्वरूपाय नमः। ॐ सुप्रीताय नमः। ॐ भक्तवत्सलाय नमः। ॐ धर्माय नमः। ॐ श्रद्धायै नमः। ॐ स्वधायै नमः। ॐ प्रेतनाशाय नमः। ॐ भूतशान्तिकराय नमः। ॐ कुलवत्सलाय नमः। ॐ दयालवे नमः। ॐ अनुकम्पाय नमः। ॐ महायशसे नमः। ॐ महाशक्तये नमः। ॐ अनन्तवीर्याय नमः। ॐ महादेवाय नमः। ॐ भूतभावनाय नमः। ॐ पितृमोक्षप्रदाय नमः। ॐ दोषनाशाय नमः। ॐ भयहराय नमः। ॐ भक्तरक्षकाय नमः। ॐ श्राद्धप्रियाय नमः। ॐ फलप्रदाय नमः। ॐ नमस्तेभ्यः नमः। ॐ सर्वेशाय नमः। ॐ नित्यशान्तिदाय नमः। ॐ पुरातनाय नमः। ॐ कल्पान्ताय नमः। ॐ सच्चिदानन्दमूर्तये नमः। ॐ अव्यक्ताय नमः। ॐ त्रिपुरान्तकाय नमः। ॐ स्तवप्रियाय नमः। ॐ श्राद्धकर्ता प्रेमप्रियाय नमः। ॐ आप्तवाच्याय नमः। ॐ सत्यानन्दाय नमः। ॐ सद्गतिप्रदाय नमः। ॐ महापुरुषाय नमः। ॐ ज्ञानीनां वन्द्याय नमः। ॐ विश्वात्मने नमः। ॐ सर्वगम्याय नमः। ॐ कल्याणाय नमः। ॐ मृत्युञ्जयाय नमः। ॐ सोमप्रियाय नमः। ॐ स्वर्गद्वारप्रदर्शकाय नमः। ॐ भूतभावनाय नमः। ॐ चतुर्वेदीभ्यः नमः। ॐ अनुकम्पिताय नमः। ॐ महाधर्माय नमः। ॐ सच्चित्सुखाय नमः। ॐ लीलामयाय नमः। ॐ आत्मस्वरूपाय नमः। ॐ स्नेहवत्सलाय नमः। ॐ ब्रह्मनिष्ठाय नमः। ॐ श्रद्धालुभ्याय नमः। ॐ पितामहाय नमः। ॐ स्वस्तिकाय नमः। ॐ सोमवांसम्भूताय नमः। ॐ योगेशाय नमः। ॐ श्रुतिसङ्ग्रहाय नमः। ॐ ऋषिगणाय नमः। ॐ देवगणाय नमः। ॐ अपस्मारनाशनाय नमः। ॐ ज्ञानप्रदाय नमः। ॐ सौम्याय नमः। ॐ त्रैलोक्यगुरुवे नमः। ॐ अग्निहोत्रप्रियाय नमः। ॐ आहुतिस्वीकारकाय नमः। ॐ यज्ञसिद्धिकराय नमः। ॐ धर्मसंस्थापकाय नमः। ॐ उपासकप्रियाय नमः। ॐ ब्रह्मवर्चसे नमः। ॐ अपत्यरक्षकाय नमः। ॐ गृहशान्तिप्रदाय नमः। ॐ स्वर्गदाता नमः। ॐ पुण्यदायकाय नमः। ॐ अपमृत्युहराय नमः। ॐ रोगनाशकाय नमः। ॐ सन्ततिकराय नमः। ॐ धनदायकाय नमः। ॐ आत्मबन्धवाय नमः। ॐ आचार्याय नमः। ॐ पुण्यवृद्धिकराय नमः। ॐ सत्सङ्गप्रियाय नमः। ॐ अमृतात्मने नमः। ॐ ब्रह्मरूपाय नमः। ॐ देवानां नमस्कृताय नमः। ॐ ब्रह्मलोकाय नमः। ॐ मोहविनाशकाय नमः। ॐ आत्मतृप्ताय नमः। ॐ पितृभ्यां नमः। ॐ सोमाय नमः। ॐ अग्निस्वात्तेभ्यः नमः। ॐ वार्हिस्देभ्यः नमः। ॐ अर्चिस्मतेभ्यः नमः। ॐ हविर्भुजेभ्यः नमः। ॐ अग्निस्वात्तपितृदेवाय नमः। ॐ वसुभ्यः नमः। ॐ रुद्राय नमः। ॐ आदित्याय नमः। ॐ ब्रह्मर्षिभ्यः नमः। ॐ देवर्षिभ्यः नमः। ॐ श्राद्धप्रियाय नमः। ॐ स्वधाकारिणे नमः। ॐ दत्तात्रेयाय नमः। ॐ यमाय नमः। ॐ धर्मराजाय नमः। ॐ वरुणाय नमः। ॐ कुशस्थली निवासिने नमः। ॐ अनन्ताय नमः। ॐ विश्वरूपाय नमः। ॐ सुप्रीताय नमः। ॐ भक्तवत्सलाय नमः। ॐ धर्माय नमः। ॐ श्रद्धायै नमः। ॐ स्वधायै नमः। ॐ प्रेतनाशाय नमः। ॐ भूतशान्तिकराय नमः। ॐ कुलवत्सलाय नमः। ॐ दयालवे नमः। ॐ अनुकम्पाय नमः। ॐ महायशसे नमः। ॐ महाशक्तये नमः। ॐ अनन्तवीर्याय नमः। ॐ महादेवाय नमः। ॐ भूतभावनाय नमः। ॐ पितृमोक्षप्रदाय नमः। ॐ दोषनाशाय नमः। ॐ भयहराय नमः। ॐ भक्तरक्षकाय नमः। ॐ श्राद्धप्रियाय नमः। ॐ फलप्रदाय नमः। ॐ नमस्तेभ्यः नमः। ॐ सर्वेशाय नमः। ॐ नित्यशान्तिदाय नमः। ॐ पुरातनाय नमः। ॐ कल्पान्ताय नमः। ॐ सच्चिदानन्दमूर्तये नमः। ॐ अव्यक्ताय नमः। ॐ त्रिपुरान्तकाय नमः। ॐ स्तवप्रियाय नमः। ॐ श्राद्धकर्ता प्रेमप्रियाय नमः। ॐ आप्तवाच्याय नमः। ॐ सत्यानन्दाय नमः। ॐ सद्गतिप्रदाय नमः। ॐ महापुरुषाय नमः। ॐ ज्ञानीनां वन्द्याय नमः। ॐ विश्वात्मने नमः। ॐ सर्वगम्याय नमः। ॐ कल्याणाय नमः। ॐ मृत्युञ्जयाय नमः। ॐ सोमप्रियाय नमः। ॐ स्वर्गद्वारप्रदर्शकाय नमः। ॐ भूतभावनाय नमः। ॐ चतुर्वेदीभ्यः नमः। ॐ अनुकम्पिताय नमः। ॐ महाधर्माय नमः। ॐ सच्चित्सुखाय नमः। ॐ लीलामयाय नमः। ॐ आत्मस्वरूपाय नमः। ॐ स्नेहवत्सलाय नमः। ॐ ब्रह्मनिष्ठाय नमः। ॐ श्रद्धालुभ्याय नमः। ॐ पितामहाय नमः। ॐ स्वस्तिकाय नमः। ॐ सोमवांसम्भूताय नमः। ॐ योगेशाय नमः। ॐ श्रुतिसङ्ग्रहाय नमः। ॐ ऋषिगणाय नमः। ॐ देवगणाय नमः। ॐ अपस्मारनाशनाय नमः। ॐ ज्ञानप्रदाय नमः। ॐ सौम्याय नमः। ॐ त्रैलोक्यगुरुवे नमः। ॐ अग्निहोत्रप्रियाय नमः। ॐ आहुतिस्वीकारकाय नमः। ॐ यज्ञसिद्धिकराय नमः। ॐ धर्मसंस्थापकाय नमः। ॐ उपासकप्रियाय नमः। ॐ ब्रह्मवर्चसे नमः। ॐ अपत्यरक्षकाय नमः। ॐ गृहशान्तिप्रदाय नमः। ॐ स्वर्गदाता नमः। ॐ पुण्यदायकाय नमः। ॐ अपमृत्युहराय नमः। ॐ रोगनाशकाय नमः। ॐ सन्ततिकराय नमः। ॐ धनदायकाय नमः। ॐ आत्मबन्धवाय नमः। ॐ आचार्याय नमः। ॐ पुण्यवृद्धिकराय नमः। ॐ सत्सङ्गप्रियाय नमः। ॐ अमृतात्मने नमः। ॐ ब्रह्मरूपाय नमः। ॐ देवानां नमस्कृताय नमः। ॐ ब्रह्मलोकाय नमः। ॐ मोहविनाशकाय नमः। ॐ आत्मतृप्ताय नमः। ॐ पितृभ्यां नमः। ॐ सोमाय नमः। ॐ अग्निस्वात्तेभ्यः नमः। ॐ वार्हिस्देभ्यः नमः। ॐ अर्चिस्मतेभ्यः नमः। ॐ हविर्भुजेभ्यः नमः। ॐ अग्निस्वात्तपितृदेवाय नमः। ॐ वसुभ्यः नमः। ॐ रुद्राय नमः। ॐ आदित्याय नमः। ॐ ब्रह्मर्षिभ्यः नमः। ॐ देवर्षिभ्यः नमः। ॐ श्राद्धप्रियाय नमः। ॐ स्वधाकारिणे नमः। ॐ दत्तात्रेयाय नमः। ॐ यमाय नमः। ॐ धर्मराजाय नमः। ॐ वरुणाय नमः। ॐ कुशस्थली निवासिने नमः। ॐ अनन्ताय नमः। ॐ विश्वरूपाय नमः। ॐ सुप्रीताय नमः। ॐ भक्तवत्सलाय नमः। ॐ धर्माय नमः। ॐ श्रद्धायै नमः। ॐ स्वधायै नमः। ॐ प्रेतनाशाय नमः। ॐ भूतशान्तिकराय नमः। ॐ कुलवत्सलाय नमः। ॐ दयालवे नमः। ॐ अनुकम्पाय नमः। ॐ महायशसे नमः। ॐ महाशक्तये नमः। ॐ अनन्तवीर्याय नमः। ॐ महादेवाय नमः। ॐ भूतभावनाय नमः। ॐ पितृमोक्षप्रदाय नमः। ॐ दोषनाशाय नमः। ॐ भयहराय नमः। ॐ भक्तरक्षकाय नमः। ॐ श्राद्धप्रियाय नमः। ॐ फलप्रदाय नमः। ॐ नमस्तेभ्यः नमः। ॐ सर्वेशाय नमः। ॐ नित्यशान्तिदाय नमः। ॐ पुरातनाय नमः। ॐ कल्पान्ताय नमः। ॐ सच्चिदानन्दमूर्तये नमः। ॐ अव्यक्ताय नमः। ॐ त्रिपुरान्तकाय नमः। ॐ स्तवप्रियाय नमः। ॐ श्राद्धकर्ता प्रेमप्रियाय नमः। ॐ आप्तवाच्याय नमः। ॐ सत्यानन्दाय नमः। ॐ सद्गतिप्रदाय नमः। ॐ महापुरुषाय नमः। ॐ ज्ञानीनां वन्द्याय नमः। ॐ विश्वात्मने नमः। ॐ सर्वगम्याय नमः। ॐ कल्याणाय नमः। ॐ मृत्युञ्जयाय नमः। ॐ सोमप्रियाय नमः। ॐ स्वर्गद्वारप्रदर्शकाय नमः। ॐ भूतभावनाय नमः। ॐ चतुर्वेदीभ्यः नमः। ॐ अनुकम्पिताय नमः। ॐ महाधर्माय नमः। ॐ सच्चित्सुखाय नमः। ॐ लीलामयाय नमः। ॐ आत्मस्वरूपाय नमः। ॐ स्नेहवत्सलाय नमः। ॐ ब्रह्मनिष्ठाय नमः। ॐ श्रद्धालुभ्याय नमः। ॐ पितामहाय नमः। ॐ स्वस्तिकाय नमः। ॐ सोमवांसम्भूताय नमः। ॐ योगेशाय नमः। ॐ श्रुतिसङ्ग्रहाय नमः। ॐ ऋषिगणाय नमः। ॐ देवगणाय नमः। ॐ अपस्मारनाशनाय नमः। ॐ ज्ञानप्रदाय नमः। ॐ सौम्याय नमः। ॐ त्रैलोक्यगुरुवे नमः। ॐ अग्निहोत्रप्रियाय नमः। ॐ आहुतिस्वीकारकाय नमः। ॐ यज्ञसिद्धिकराय नमः। ॐ धर्मसंस्थापकाय नमः। ॐ उपासकप्रियाय नमः। ॐ ब्रह्मवर्चसे नमः। ॐ अपत्यरक्षकाय नमः। ॐ गृहशान्तिप्रदाय नमः। ॐ स्वर्गदाता नमः। ॐ पुण्यदायकाय नमः। ॐ अपमृत्युहराय नमः। ॐ रोगनाशकाय नमः। ॐ सन्ततिकराय नमः। ॐ धनदायकाय नमः। ॐ आत्मबन्धवाय नमः। ॐ आचार्याय नमः। ॐ पुण्यवृद्धिकराय नमः। ॐ सत्सङ्गप्रियाय नमः। ॐ अमृतात्मने नमः। ॐ ब्रह्मरूपाय नमः। ॐ देवानां नमस्कृताय नमः। ॐ ब्रह्मलोकाय नमः। ॐ मोहविनाशकाय नमः। ॐ आत्मतृप्ताय नमः। ॐ पितृभ्यां नमः। ॐ सोमाय नमः। ॐ अग्निस्वात्तेभ्यः नमः। ॐ वार्हिस्देभ्यः नमः। ॐ अर्चिस्मतेभ्यः नमः। ॐ हविर्भुजेभ्यः नमः। ॐ अग्निस्वात्तपितृदेवाय नमः। ॐ वसुभ्यः नमः। ॐ रुद्राय नमः। ॐ आदित्याय नमः। ॐ ब्रह्मर्षिभ्यः नमः। ॐ देवर्षिभ्यः नमः। ॐ श्राद्धप्रियाय नमः। ॐ स्वधाकारिणे नमः। ॐ दत्तात्रेयाय नमः। ॐ यमाय नमः। ॐ धर्मराजाय नमः। ॐ वरुणाय नमः। ॐ कुशस्थली निवासिने नमः। ॐ अनन्ताय नमः। ॐ विश्वरूपाय नमः। ॐ सुप्रीताय नमः। ॐ भक्तवत्सलाय नमः। ॐ धर्माय नमः। ॐ श्रद्धायै नमः। ॐ स्वधायै नमः। ॐ प्रेतनाशाय नमः। ॐ भूतशान्तिकराय नमः। ॐ कुलवत्सलाय नमः। ॐ दयालवे नमः। ॐ अनुकम्पाय नमः। ॐ महायशसे नमः। ॐ महाशक्तये नमः। ॐ अनन्तवीर्याय नमः। ॐ महादेवाय नमः। ॐ भूतभावनाय नमः। ॐ पितृमोक्षप्रदाय नमः। ॐ दोषनाशाय नमः। ॐ भयहराय नमः। ॐ भक्तरक्षकाय नमः। ॐ श्राद्धप्रियाय नमः। ॐ फलप्रदाय नमः। ॐ नमस्तेभ्यः नमः। ॐ सर्वेशाय नमः। ॐ नित्यशान्तिदाय नमः। ॐ पुरातनाय नमः। ॐ कल्पान्ताय नमः। ॐ सच्चिदानन्दमूर्तये नमः। ॐ अव्यक्ताय नमः। ॐ त्रिपुरान्तकाय नमः। ॐ स्तवप्रियाय नमः। ॐ श्राद्धकर्ता प्रेमप्रियाय नमः। ॐ आप्तवाच्याय नमः। ॐ सत्यानन्दाय नमः। ॐ सद्गतिप्रदाय नमः। ॐ महापुरुषाय नमः। ॐ ज्ञानीनां वन्द्याय नमः। ॐ विश्वात्मने नमः। ॐ सर्वगम्याय नमः। ॐ कल्याणाय नमः। ॐ मृत्युञ्जयाय नमः। ॐ सोमप्रियाय नमः। ॐ स्वर्गद्वारप्रदर्शकाय नमः। ॐ भूतभावनाय नमः। ॐ चतुर्वेदीभ्यः नमः। ॐ अनुकम्पिताय नमः। ॐ महाधर्माय नमः। ॐ सच्चित्सुखाय नमः। ॐ लीलामयाय नमः। ॐ आत्मस्वरूपाय नमः। ॐ स्नेहवत्सलाय नमः। ॐ ब्रह्मनिष्ठाय नमः। ॐ श्रद्धालुभ्यः नमः। ॐ पितामहाय नमः। ॐ स्वस्तिकाय नमः। ॐ सोमवांसम्भूताय नमः। ॐ योगेशाय नमः। ॐ श्रुतिसङ्ग्रहाय नमः। ॐ ऋषिगणाय नमः। ॐ देवगणाय नमः। ॐ अपस्मारनाशनाय नमः। ॐ ज्ञानप्रदाय नमः। ॐ सौम्याय नमः। ॐ त्रैलोक्यगुरुवे नमः। ॐ अग्निहोत्रप्रियाय नमः। ॐ आहुतिस्वीकारकाय नमः। ॐ यज्ञसिद्धिकराय नमः। ॐ धर्मसंस्थापकाय नमः। ॐ उपासकप्रियाय नमः। ॐ ब्रह्मवर्चसे नमः। ॐ अपत्यरक्षकाय नमः। ॐ गृहशान्तिप्रदाय नमः। ॐ स्वर्गदाता नमः। ॐ पुण्यदायकाय नमः। ॐ अपमृत्युहराय नमः। ॐ रोगनाशकाय नमः। ॐ सन्ततिकराय नमः। ॐ धनदायकाय नमः। ॐ आत्मबन्धवाय नमः। ॐ आचार्याय नमः। ॐ पुण्यवृद्धिकराय नमः। ॐ सत्सङ्गप्रियाय नमः। ॐ अमृतात्मने नमः। ॐ ब्रह्मरूपाय नमः। ॐ देवानां नमस्कृताय नमः। ॐ ब्रह्मलोकाय नमः। ॐ मोहविनाशकाय नमः। ॐ आत्मतृप्ताय नमः। ॐ पितृभ्यां नमः। ॐ सोमाय नमः। ॐ अग्निस्वात्तेभ्यः नमः। ॐ वार्हिस्देभ्यः नमः। ॐ अर्चिस्मतेभ्यः नमः। ॐ हविर्भुजेभ्यः नमः। ॐ अग्निस्वात्तपितृदेवाय नमः। ॐ वसुभ्यः नमः। ॐ रुद्राय नमः। ॐ आदित्याय नमः। ॐ ब्रह्मर्षिभ्यः नमः। ॐ देवर्षिभ्यः नमः। ॐ श्राद्धप्रियाय नमः। ॐ स्वधाकारिणे नमः। ॐ दत्तात्रेयाय नमः। ॐ यमाय नमः। ॐ धर्मराजाय नमः। ॐ वरुणाय नमः। ॐ कुशस्थली निवासिने नमः। ॐ अनन्ताय नमः। ॐ विश्वरूपाय नमः। ॐ सुप्रीताय नमः। ॐ भक्तवत्सलाय नमः। ॐ धर्माय नमः। ॐ श्रद्धायै नमः। ॐ स्वधायै नमः। ॐ प्रेतनाशाय नमः। ॐ भूतशान्तिकराय नमः। ॐ कुलवत्सलाय नमः। ॐ दयालवे नमः। ॐ अनुकम्पाय नमः। ॐ महायशसे नमः। ॐ महाशक्तये नमः। ॐ अनन्तवीर्याय नमः। ॐ महादेवाय नमः। ॐ भूतभावनाय नमः। ॐ पितृमोक्षप्रदाय नमः। ॐ दोषनाशाय नमः। ॐ भयहराय नमः। ॐ भक्तरक्षकाय नमः। ॐ श्राद्धप्रियाय नमः। ॐ फलप्रदाय नमः। ॐ नमस्तेभ्यः नमः। ॐ सर्वेशाय नमः। ॐ नित्यशान्तिदाय नमः। ॐ पुरातनाय नमः। ॐ कल्पान्ताय नमः। ॐ सच्चिदानन्दमूर्तये नमः। ॐ अव्यक्ताय नमः। ॐ त्रिपुरान्तकाय नमः। ॐ स्तवप्रियाय नमः। ॐ श्राद्धकर्ता प्रेमप्रियाय नमः। ॐ आप्तवाच्याय नमः। ॐ सत्यानन्दाय नमः। ॐ सद्गतिप्रदाय नमः। ॐ महापुरुषाय नमः। ॐ ज्ञानीनां वन्द्याय नमः। ॐ विश्वात्मने नमः। ॐ सर्वगम्याय नमः। ॐ कल्याणाय नमः। ॐ मृत्युञ्जयाय नमः। ॐ सोमप्रियाय नमः। ॐ स्वर्गद्वारप्रदर्शकाय नमः। ॐ भूतभावनाय नमः। ॐ चतुर्वेदीभ्यः नमः। ॐ अनुकम्पिताय नमः। ॐ महाधर्माय नमः। ॐ सच्चित्सुखाय नमः। ॐ लीलामयाय नमः। ॐ आत्मस्वरूपाय नमः। ॐ स्नेहवत्सलाय नमः। ॐ ब्रह्मनिष्ठाय नमः। ॐ श्रद्धालुभ्यः नमः। ॐ पितामहाय नमः। ॐ स्वस्तिकाय नमः। ॐ सोमवांसम्भूताय नमः। ॐ योगेशाय नमः। ॐ श्रुतिसङ्ग्रहाय नमः। ॐ ऋषिगणाय नमः। ॐ देवगणाय नमः। ॐ अपस्मारनाशनाय नमः। ॐ ज्ञानप्रदाय नमः। ॐ सौम्याय नमः। ॐ त्रैलोक्यगुरुवे नमः। ॐ अग्निहोत्रप्रियाय नमः। ॐ आहुतिस्वीकारकाय नमः। ॐ यज्ञसिद्धिकराय नमः। ॐ धर्मसंस्थापकाय नमः। ॐ उपासकप्रियाय नमः। ॐ ब्रह्मवर्चसे नमः। ॐ अपत्यरक्षकाय नमः। ॐ गृहशान्तिप्रदाय नमः। ॐ स्वर्गदाता नमः। ॐ पुण्यदायकाय नमः। ॐ अपमृत्युहराय नमः। ॐ रोगनाशकाय नमः। ॐ सन्ततिकराय नमः। ॐ धनदायकाय नमः। ॐ आत्मबन्धवाय नमः। ॐ आचार्याय नमः। ॐ पुण्यवृद्धिकराय नमः। ॐ सत्सङ्गप्रियाय नमः। ॐ अमृतात्मने नमः। ॐ ब्रह्मरूपाय नमः। ॐ देवानां नमस्कृताय नमः। ॐ ब्रह्मलोकाय नमः। ॐ मोहविनाशकाय नमः। ॐ आत्मतृप्ताय नमः।